विश्वोता वायुः सन्तु वानावात अभिनो गृणन्तु विष्टम्भो दिवो धरुण पृथिव्या अस्येषा नाजगतो विश्वपत्नी महादेव्यै च विद्महे त्रिभुवत्यै च धीमहि तन्नो नीरा प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः शान्तः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं भस्येमाक्षिभिर्जयित्राः शरीरङ्गे पुष्पवागुंधस्तनोभिः यशेम देवः संविदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मणे नमो अश्वग्नये नमः पृथिव्यै नमः ओषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहदे करोमि। ॐ शान्ति शान्ति शान्तिः। ॐ नमो वाचे यातो विदाय राजस्ये वाचे नमो नमो वाचे नमो वाचस्पतये नमर्यभ्यो मन्त्रगच्छो मन्त्रपदेभ्यो मामांशयो मन्त्रगतो मन्त्रपदयः परादाम् वैश्वदेवीं वाचमध्यादकं शिवामनस्तां दुष्टां देवेभ्यः शर्म मेद्योः शर्म पृथिवी शर्म विश्वमिदं जगतो शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापते भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तरणं मे प्रजायै पशूनां भूयानुपस्तरणमहं प्रजायै पशूनां